अथ श्री रामरक्षास्तोत्रम् विनियोगः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। अथ ध्यानं। ध्यायेदाजानुबाहुं घृतसरधनुषं बद्यपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डलं रामचन्द्रम्। अथ रामरक्षास्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूढधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुर्मा विभुङ्क्तमजं विभुं। रामरक्षां पठेत् प्राज्ञः पापघ्नि सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुते घ्राणां पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु शक्तिनि हनुमत्प्रभुः। उरु रघुत्तमः पातु रक्षः कुलविनाशकृताः। जानुनि सेत्कृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणः श्रीदः पातु रामाखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणक्षद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः। तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जिनाम्बरौ फलमूलशिनौ दन्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ। आतसज्जधनुषा विस्पृशा वक्षया सुनिसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणाग्रतः पथि सदैव गच्छतां। सन्नदः कवची खड्गे चापबाणो धरो युवा गच्छन् मनोरथान्नश्च रामः पातु सलक्ष्मणः। रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्यो यो रघुत्तमः। वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नानं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं ररङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बोधिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमु रामाय तस्मै नमः। रामान्नास्ति परायण परतरं रामस्य दासोऽस्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री जानकी स्तुति। श्री गणेशाय नमः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं। भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधूरिणां त्वां नमामि जनकात्मजा। अनुग्रहपरामृद्धिं मनघां हरिवल्लभां। आत्मविद्यां त्रयीरूपां उमारूपां नमाम्यहं। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां। नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरं। पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननां। आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गी भजामि सततं हृदा। अथ श्री पंचमुख हनुमत् कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमत् कवचस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पंचमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्ति, क्रौं कीलकं, क्रुं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं। बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं। दंष्ट्राकरालवदनं भ्रिकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजोवपुषं भीषणं भयनाशनं। पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं। सर्वनागप्रशमनं विषभूताधिकृन्तनम्। उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं। पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं। जघान शरणं तस्यास्वर सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं। मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहं। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं। पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं। शशाङ्कशिखरं कपिराजवयं। पीताम्बरादिमुकुटैरुपशोभिताङ्ग। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं। सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुन सखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्त समुद्र निर्लंघनाय पिंगल नयनायामित विक्रमाय सूर्यबिंब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालंकृताय संजीवनी संजीवितांगदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकंध विश्वंधनाय रामेष्टाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रु संहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः। सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पंचमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पंचमुखवीर हनुमते स्वाहा। भूत प्रेत पिशाच ब्रह्मराक्षस साकिनी डाकिन्यन्तरिक्षग्रह पर्यंत्र परमंत्र चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्रवर प्रसादाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रु निवारणं द्विवारं तु पठे नित्यं पुत्रपौत्र प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवं कवचस्मरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्। अथ ध्यानम्। ध्यायेदाजानुबाहुं घृतसरधनुषं बद्यपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डलं रामचन्द्रम्। अथ रामरक्षास्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पूषां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूढधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुर्मा विभुङ्क्तमजं विभुं। राम रक्षां पठेत् प्राज्ञः पापघ्नि सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुते घ्राणां पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु शक्तिनि हनुमत्प्रभुः। उरु रघुत्तमः पातु रक्षः कुलविनाशकृताः। जानुनि सेत्कृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणः श्रीदः पातु रामाखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायुः सुखी पुत्री विजये विनयी भवेत्। पातालभूतलव्योम चारिणक्षद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जयत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः। तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जिनाम्बरौ फलमूलशिनौ दन्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ। आतसज्जधनुषा वृष्पृशा वक्षया सुनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणाग्रतः पथि सदैव गच्छतां। सन्नदः कवची खड्गी चापबाणोधरो युवा गच्छन् मनोरथान्नश्च रामः पातु स लक्ष्मणः। रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्यो यो रघुत्तमः। वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः। जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री राम राम रघुनंदन राम राम। श्री राम राम भरताग्रज राम राम। श्री राम राम रणकर्कश राम राम। श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणो मनसा स्मरामि। श्री रामचंद्र चरणो वचसा गृह्णामि। श्री रामचंद्र चरणो शिरसा नमामि। श्री रामचंद्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्रः। स्वामी रामो मत्सखा रामचंद्रः। सर्वस्वं मे रामचंद्रो दयालुर्। नानं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं ररङ्गधीरं राजीवनेत्रं रघुवंशनाथं, कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बोधिमतां वरिष्ठं, वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुजन्तं राम रामेति मधुरं मधुराक्षरम्, आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां, लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां, तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमु रामाय तस्मै नमः। रामान्नास्ति परायण परतरं रामस्य दासोऽस्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। राम रामेति रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री जानकी स्तुति। श्री गणेशाय नमः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं, जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं, विदेहराजतनयां राघवानन्दकारिणीं। भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां, पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं। पतिव्रताधूरिणां त्वां नमामि जनकात्मजा, अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम्। आत्मविद्यां त्रयीरूपां उमारूपां नमाम्यहं। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां, नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरं, पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं, नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां। सीतां सर्वानवद्याङ्गी भजामि सततं हृदा। अथ श्री पंचमुख हनुमत् कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमत् कवचस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पंचमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्ति, क्रौं कीलकं, क्रुं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी, यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं, बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। कुर्वन्तो वानरं वक्त्रम् कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूताधिकृन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यास्वर सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं शशाङ्कशिखरं कपिराजवयं पीताम्बरादिमुकुटैरुपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अंजनीसुत इति कीलकं श्रीरामदूत हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट् क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्चनयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मंत्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकन्ध विस्वन्धनाय रामेष्टाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रु संहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पंचमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकल प्रयोजन निर्वाहकाय स्वाहा। ॐ अंजनी सुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचंद्र कृपापादुकाय महावीर्य प्रमथनाय ब्रह्मांडनाथाय कामदाय पंचमुख वीर हनुमते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस साकिनी डाकिन्यंतरिक्ष ग्रह पर्यंत्र परमंत्रोच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्रवर प्रसादाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपे स्तोत्रं सर्वशत्रु निवारणं द्विवारं तु पठे नित्यं पुत्र पौत्र प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यम् इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं। सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्। अथ ध्यानम्। ध्यायेदाजानुबाहुं घृतसरधनुषं बद्यपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डलं रामचन्द्रम्। अथ रामरक्षास्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पूषां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासितूढधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुर्मा विभुङ्क्तमजं विभुं। रामरक्षां पठेत् प्राज्ञः पापघ्नि सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः श्रुते घ्राणां पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु शक्तिनि हनुमत्प्रभुः। उरु रघुत्तमः पातु रक्षः कुलविनाशकृताः। जानुनि सेत्कृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषणः श्रीदः पातु रामाखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् स चिरायुः सुखी पुत्री विजये विनये भवेत्। पातालभूतलव्योम चारिणक्षद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः। तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जिनाम्बरौ फलमूलशिनौ दन्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघुत्तमौ। आतसज्जधनुषा वृष्पृशा वक्षया सुनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणाग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गे चापबाणोधरो युवा गच्छन्मनोरथान्नश्च रामः पातु सलक्ष्मणः। रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्यो यो रघुत्तमः वेदान्तविद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमः। इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः। अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री राम राम रघुनंदन राम राम श्री राम राम भरताग्रज राम राम श्री राम राम रणकर्कश राम राम श्री राम राम शरणं भव राम राम। श्री रामचंद्र चरणो मनसा स्मरामि श्री रामचंद्र चरणो वचसा गृह्णामि श्री रामचंद्र चरणो शिरसा नमामि श्री रामचंद्र चरणो शरणं प्रपद्ये। माता रामो मत्पिता रामचंद्रः स्वामी रामो मत्सखा रामचंद्रः सर्वस्वं मे रामचंद्रो दयालुर्नानं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं। लोकाभिरामं ररङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बोधिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहिता निशाचरचमु रामाय तस्मै नमः। रामान्नास्ति परायण परतरं रामस्य दासोऽस्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री जानकी स्तुति। श्री गणेशाय नमः। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं। दारिघ्नरणसंहर्त्री भक्तानाभीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमिर्दुहितरं विद्यां नमामि प्रकृतिं शिवां। पौलस्त्यैश्वर्यसन्त्री भक्ताभीष्टां सरस्वतीं पतिव्रताधूरिणां त्वां नमामि जनकात्मजा। अनुग्रहपरामृद्धिं मनघां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहम्। प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनया शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं। नमामि धर्मनिलयां करुणां वेदमातरं पद्मालया पद्महस्तां विष्णुवक्षस्थलालयां। नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम्। आह्लादरूपिणीं सिद्धि शिवां शिवकरी सतीं। नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवद्याङ्गी भजामि सततं हृदा। अथ श्री पंचमुख हनुमत् कवचम्। ॐ श्री पंचवदनायाञ्जनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमत् कवचस्य ब्रह्मा ऋषिः, गायत्री छन्दः, पंचमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्ति, क्रौं कीलकं, क्रुं कवचं, क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। कुर्वन्तो वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रिकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं। पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूताधिकृन्तनम्। उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं। जघान शरणं तस्यास्वर सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खङ्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतं। मुष्टिं कोमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहं। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वाश्चर्यमयदेव हनुमद्विश्वतोमुखं पश्चास्यामच्युतं नेक विचित्रवर्णं वक्त्रं। शशाङ्कशिखरं कपिराजवयं पीताम्बरादिमुकुटैरुपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं। परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुश्चति मुश्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोत्तरमुखाय दिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनायोद्धर्मुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्री पञ्चमुख हनुमन् मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुख वीर हनुमान देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकं श्रीरामदूत हनुमत्प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट् क्रोशास्वक्रान्वितं दिव्यालङ्करणं त्रिपश्च नयनं दैदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाकुशादिहलं खटाङ्गं फणिभुरुहं दशभुजं सर्वारिविरापहम्। अथ मन्त्र। ॐ श्रीरामदूतायाञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्र निर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गदल लक्ष्मण महाकपि सैन्य प्राणदाय दशकन्ध विस्वन्धनाय रामेष्टाय फाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय बम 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 वौषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फम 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय लुम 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 आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कट मर्कटाय धम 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 शत्रुस्तंभनाय स्वाहा। ॐ टम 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 कूर्ममूर्तये पंचमुख वीर हनुमते परयंत्र परमंत्रोच्चाटनाय स्वाहा। ॐ कं खं गं घं डं चं छं जं छं इं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं सं शं ह लं छ स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुख हनुमते टम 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 सकल शत्रु संहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रौं ह्रः सकलभूतप्रेतमदनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पंचमुख हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखायादिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीर हनुमते स्वाहा। भूतप्रेत पिशाच ब्रह्मराक्षस शाकिनी डाकिन्यन्तरिक्षग्रह पर्यन्त्र परमन्त्रोच्चाटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पञ्चमुखवीर हनुमते श्रीरामचन्द्रवर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवच पठेन्नर एकवारं जपेस्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षट्वारं च पठे नित्यं सर्वदेववशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यम् इष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवं कवचस्मतरणेनैव महाबालमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत् कवचं संपूर्णम्।